ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदम् रूपम् परम् दर्शितमात्मयोगात्। तेजोमयम् विश्वमनन्तमाद्यम् यन्मे त्वदन्येन न दृष्टपूर्वम्। न वेदयज्ञाध्ययनैः न दानैः न च क्रियाभिर्न तपोभिरुग्रैः। एवम् रूपः शक्य अहम् नृलोके द्रष्टुम् त्वदन्येन कुरु प्रवीर। मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपम् घोरमीदृन्ममेदम्। व्यपेतभीप्रीतमनाः पुनस्त्वम् तदेव मे रूपमिदम् प्रपश्य। सञ्जय उवाच इत्यर्जुनम् वासुदेवस्तथोक्त्वा स्वकम् रूपम् दर्शयामास भूयः। आश्वासयामास च भीतमेनम् भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदम् मानुषम् रूपम् तव सौम्यम् जनार्दन। इदानीमस्मि संवृत्तः सचेताः